ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं तृतीयस्कन्ध त्रयोत्रिंशोऽध्यायः। देवहूतिंकर तत्त्वज्ञान लाभ भो मोक्षपद प्राप्ति। मैत्रेय उवाच एवं निशम्य कपिलस्य वचो जनित्री सा कर्दमस्य दयिता किलदेवहूति विश्वस्तमोहपटला तमभिप्रणम्य तुष्टावतत्त्वविषयाङ्कितसिद्धिभूमिं। देवहूतिरुवाच अथाप्योजन्तः सलिले शयानं भूतेन्द्रियार्थात्ममयं वपुस्ते गुणप्रवाहं सदशेषबीजं ददौ स्वयं जठरजावज्जातः स एव विश्वस्य भवान् विधत्ते गुणप्रवाहेण विभक्तबीज्य सर्गाद्यन्यो वितथ्याभिसन्धि आत्मेश्वरतर्क्यसहस्रशक्तिः स त्वं भ्रूतो मे जठरेण नाथ कथं नुजस्योदर एतदासीत् विश्वं जुगान्ते वटपत्र एकः शेते स्म माया शिशुरङ्घ्रिपानः त्वं देहतन्त्रः प्रशमाय पाप्ननां निदेशभाजां च विभो विभूते यथावतारा तव शुकरादय तथायमत्पात्मा पथोपलब्धये जन्नामधेय श्रवणानुकीर्तनात् यत्प्रवहणात् यत्स्मरणात् अपि क्वचित् स्वादोऽपि सद्यः श्रवणाय कल्पते कुतः पुनस्ते भगवन् अन्नुदर्शनात् ओहो बत स्वपततो गर्यान् यज्जिह्वाग्रे वर्तते नाम तुभ्यं ते पुस्तपस्ते जुहुः शश्नुराज्या ब्रह्मानुचूर्णाम गृह्णन्ति जेते त्वामहं ब्रह्म परं पुमांसं प्रत्यक्षस्रोतस्यात्मनि संविभाव्यं स्वतेजसा ध्वस्तगुणप्रवाहं वन्दे विष्णुं कपिलं वेदगर्भम्। मैत्रेय उवाच पीडितो भगवान् एवं कपिलाक्ष परः पुमान्
वाचा विक्लवयत्याह मातरं मातृवत्सलः। कपिल उवाच मार्गेण नैवातस्ते सुसेव्येनोदितेन मे आस्थितेन परां काष्ठाम् अचिरातवरोत्स्यसि। श्रद्धत्स्वैतन्मतं मह्यं दृष्टं यत् ब्रह्मवादिभिः येन माम् अभवं माया येन माम् अभवं जाया मृत्युं मृत्युञ्च तद्विदः। मैत्रेय उवाच इति प्रदर्श्य भगवान् सतीं तामात्मनो गतिं स्वमात्रा ब्रह्मवादिन्या कपिलोऽनुमतो जजो। सा चापि तनयोक्तेन योगादेशेन जोगजुक् तस्मिन् साश्रमवापीडे सरस्वत्याः समाहिता। अभिज्ञा भगः कपीशान् जटिलान् कुटिलालोकान् आत्मानं चोग्रतपसा बिभ्रति तीर्णं कृशम्। प्रजापतेः कर्दमस्य तपयोगविजृम्भितं स्वगार्हस्थ्यं मनोपम्यं प्रार्थ्यं वैमानिकैरपि। पयः तेन निभाः सज्जा दन्तारुक्मपरिच्छदा आसनानि च हैमानि सुस्पर्शास्तरणानि च स्वच्छस्फटिककुड्येषु महामारकतेषु च रत्नप्रदीपाभान्ति ललना रत्नसंयुता। गृहोद्यानं कुसुमितैरम्यं बौहमरद्रुमैः कुजद्विहङ्गमिथुनं गायन्मत्तमनुव्रतम्। यत्र प्रविष्टमात्मानं विबुधानुचरा जगु वाप्यामुत्पलगन्धीन्यां कर्दमेनोपलालितम्। हित्वा तदीप्सिततमम् अप्याख्याखण्डलजोषितां किञ्चित् चकारवदनं पुत्रविश्लेषणातुरा। वनं प्रव्रजिते पत्या अपतद्विपत्या विरहातुरा ज्ञातो तत्प्राप्यभून्यस्ते वत्से गौरीव वत्सला। तमेव ध्यायति देवम् अप्यतं कपिलं हरिं बभूवाचिरतो वत्स निःस्पृहा तादृशे गृहे। ध्यायति भगवद्रूपं यदाह ध्यानगोचरं श्रुतः प्रसन्नवदनं समस्तव्यस्तचिन्तया। भक्तिप्रवाहयोगेन वैराग्येण बलीयसा युक्तानुष्ठानजातेन ज्ञानेन ब्रह्महेतुना विशुद्धेन तदात्मानम् आत्मना विश्वतोमुखं स्वानुभूत्या तिरोभूत मायागुणविशेषणम्। ब्रह्मण्यो अवस्थितमति भगवत्यात्मसंश्रये निवृत्त जीवापत्तित्वात् क्षीणक्लेशाप्तनिर्वृतिः। नित्यारूढ समाधित्वात् परावृत्त गुणभ्रमा न संस्मार तदात्मानं स्वप्ने दृष्टं विबोधितः। तद्देह पुरतः कोश अप्यकृशश्चाध्यसंभवात् बभौ मलैरवच्छन्नः सधूमैव पावकः। स्वाङ्गं तपयोगमयं मुक्तकेशं गताम्बरं दैवगुप्तं न बुबुधे वासुदेव प्रविष्टधि। एवं सा कपिलोक्तेन मार्गेणाचिरतः परम् आत्मानं ब्रह्मनिर्वाणं भगवन्तं ववापः। तद्विरासीत् पुण्यतमं क्षेत्रं त्रैलोक्यविश्रुतं नाम्ना सिद्धपदं यत्र सा संसिद्धिम् उपेयुषी। तस्यास्तत् योगविद्युतम् अर्त्यं मर्त्यम् अभुत्सरेत्
श्रोतसां प्रवरा सौम्य सिद्धिदा सिद्धसेविता कपिलोऽपि महायोगी भगवान् पितुराश्रमात् मातरं समनुज्ञाप्य प्रागुदीचिं दिशं जजो सिद्धचारणगन्धर्वैर्मुनिभिश्चाप्सरो गणैः स्तूयमानः समुद्रेण दत्तार्हणनिकेतनः आस्ते योगं समस्थाय साङ्ख्याचार्यै अभिस्तुतः त्रयाणामपि लोकानाम् उपसन्त्यै समाहितः एतन्निगदितं तात यत्पृष्टोऽहं तवानघ कपिलस्य च संवादो देवहूत्याश्च पावनः ज इदं मनुस्मृति जोभिधत्ते कपिलमुने मतमात्मजोगगुह्यं भगवती कृतधी सुपर्णकेता बुपलभते भगवत्पदारविन्दम् इति श्रीमद्भागवते महापुराणे वैयासिक्यां अष्टादशसहस्र्यां पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलयोपाख्याने त्रयोस्त्रिंशोऽध्यायः भीमशापिरणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु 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 इति तृतीयस्कन्धः हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओम्।